समुत्पन्नम् सर्व संतोषकारकम् घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम् स्नानं समर्पयामि घृतस्नानान्ते शुद्धोदक स्नानम् समर्पयामि शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते मधु स्नानम् ॐ मधुपदारेदायते मधुक्षरन्ति सिन्धवः माधवीर्नः सन्तु मोघधीः मधुनक्तमुतोखसो मधुमत्पातिमघुङ्रजः मधुयोरस्तु नः पीता मधुमान्नो वनस्पतिर्मधुमान् अस्तु सोच्यः माधवीर्गावो भवन्तु नः पुष्पेषमुद्भूतम् सुस्वादु मधुरम् मधु तेजः पुष्टिकरम् दिव्यम् स्नानार्थम् प्रतिगृह्यताम् स्नानम् समर्पयामि मधु स्नानान्ते शुद्धोदक स्नानम् शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शर्करास्नानम् ॐ महापाघुरशमुद्वयसघुं सूर्ये सन्दघुं समाहितम् अपाघुरस्यजोरसस्तम्भ गृह्णाव्युत्तमामुपायामग्रहीतो सीन्द्रायद्वाजुष्ठं गृह्णाव्ये कतेजोधीरेन्द्रायद्वा जुष्टतमम् इक्षुसारसमद्भूता शर्करा पुष्टिकारिका मलापहारिका देव्यां स्नानार्थं प्रतिगृह्यताम् शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं शुद्धोदक जलस्नानं समर्पयामि शुद्धोदक जलस्नानान्ते मिलित पञ्चामृतस्नानम् ॐ मा पञ्च नद्यः सरस्वतीमपियन्ति शुश्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरित पञ्चामृतं मया नीतं पयोदति घृतं मधु शर्करा च शमायुक्तं स्नानार्थं प्रतिगृह्यताम् पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते अन्धोदकस्नानम् त्वां गन्धर्वानिन्द्रसुवां बृहस्पतिः त्वां औषधे सोमो राजा विद्वान् क्ष्मा रामुचियत मनसः काममातोर्यं राजः सत्यमशीमहि पशूनां रूपमन्नस्यामयि श्रीश्रयतां यशः गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते उद्वर्तस्नानम् हरि ओम् देहि शोभाग्यमारोग्यम् देहि मे परमं सुखम् रूपं देहि जयं देहि यशो देहि दिशो जहि अग्निसुरा
अपुंशुः पृथ्यतां परुः परुः गन्धसे सोम भवतु मलाय रसो अच्युतः कृष्णानां समर्पयामि उज्ज्वल कृष्णानां ते शुद्धोद कृष्णानां आपोहिषामय भ्रुवस्तान ऊर्जे दधातय महेरणाय चक्षसे शुद्धोदक्ष्णानं समर्पयामि शुद्धोदक्ष्णानां ते ततो महाभिषेकम् ಭಟ್ಟಾಮರ ಕಲಿಯುತಾನಾಕರ ಮಂಜೀರ್ ನಂದನೇ
अहमस्मि नाम
अहमिन्द्राग्निहमस्तुना उभौ अहं सोमः तुष्टारं पूषणं भगवन् ददामि अहं ददामि द्रविणमस्मत्य सुकरादि यजमानाय शुनवते अहमसुमेतरमस्य मोदनो योजनस्मतः समुद्रे स देवीं सम्परहाप्नोरे नमो देवी महादेवी शिवाय शततं नमः कामकिनिवरणां तपसा जलन्तीं वैरोचनीं खर्म फले सुदुष्टाम् देवी मार्गमजन्ता देवास्तां विश्वरूपाः पशवो वदन्ति कालरात्रिं ब्रह्मसुतां वैष्णवमिस्कन्दमातरम् महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि अधिकरिया धनिष्ठ रक्षया विदिता तव कामो योनि कमलापतिरपाणि गुहाः सामास ऋष्वा रविन्द्रः एषात्मशक्तिः एवं वेद शोकं तरति शेषाशोमशवः अनन्तां शुद्धां शरण्यां शिवदां शिवा सूर्योपाम श्रोतबिन्दु संयुक्ताश्रुतीयकः महादेवी महाभेविनाशिनी स्वरूपं ब्रह्म धियो निदानन्तेन समादुच्यते यस्यालक्ष्यमनोपलक्ष्यते तस्मादुच्यते अलक्ष्या एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अदेवोच्यते यज्ञैरनन्तालक्षा जैकारैकेति मन्त्राणां मातृका देवी सप्तानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी महादेव्याः प्रातर्धीयानो रात्रिकृतं पापं नाशयति शीतीत्रिय सन्ध्यायां कृत्वा राक्षित्य होति प्राणप्रतिष्ठायां कृत्वा प्राणानां प्रतिष्ठा भवति महामृत्युं तरति एवं वेद इत्युपनिषत् नमस्तस्यै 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 नमो नमः
रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु निद्रा रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु क्षुधा रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु छाया रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु शक्ति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु कृष्णा रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु शांति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु जाति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु लज्जा रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु शांति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु श्रद्धा रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु कांति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु लक्ष्मी रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु रक्ति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु स्मृति रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु दया रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु तुष्टि रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु मातृ रूपेण संतिता नमस्ते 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 नमो नमः देवी सर्वभूतेषु भ्रांति रूपेण संतिता नमस्ते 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 नमो नमः प्रियाणाम अधिष्ठा त्रिभूतानां जागृत्या भूतेषु सर्वस्य व्याप्तिरेव नमो नमः नमस्ते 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 नमो नमः स्तुता सुरे पूर्वमग्रे संशया तथा सुरेन्द्रेण दिने सुसेविता करोतु सानाच्छु महेतरि सुरे सुवान भद्राणि वहन्तु चापरा या साम्प्रतं च नमस्यते या च स्मृतदक्षणमेव हन्तिना शरीरा परोमर्तिविनम्रमूर्तिभिः दुर्गा दिव्ये नमः राजराजेश्वरे दिव्ये नमो नमः ततो महाभिषेकं समर्पयामि दोदक स्नानम्।